हरिः ओम् श्रीगुरुभ्यो नमः. These slokas are recorded by separating the stanza word by word for easy learning. Please share your feedback in the comment. Kindly subscribe and share with others. Om Namo Bhagavate Vasudevaya. Om Namo Narayanaya. Sloka 8. Balrama realized that he was being carried far away. So he increased his weight using his divine power. The demon could no longer bear the weight and revealed his true terrifying form, which even Balarama was amazed to see. ஸ்லோகம் 8. பலராமர் தன்னை மிக தொலைவிற்கு எடுத்துச் செல்லப்படுவதை உணர்ந்தார். அதனால் தன் தெய்வீக சக்தியால் தனது எடையை அதிகரித்தார். அசுரன் அதனை தாங்க முடியாமல் தன் உண்மையான கொடூரமான உருவத்தை வெளிப்படுத்தினான். அதை பார்த்த பலராமரே ஆச்சரியமடைந்தார். श्रीमन् नारायणीयं दशकं 57 श्लोका 8 त्वत् दूरं गमयन्तं तं त्वत् दूरं गमयन्तं तं त्वद्दूरं गमयन्तं तं त्वद्दूरं गमयन्तं तं त्वद्दूरं गमयन्तं तं दृष्ट्वा हलिनि दृष्ट्वा हलिनि दृष्ट्वा हलिनि विहितगरिमभरे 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 दृष्ट्वा हलिनि विहितगरिमभरे दृष्ट्वा हलिनि विहितगरिमभरे दृष्ट्वा हलिनि विहितगरिमभरे त्वद्दूरं गमयन्तं तं दृष्ट्वा हलिनि विहितगरिमभरे त्वद्दूरं गमयन्तं तं दृष्ट्वा हलिनि विहितगरिमभरे त्वद्दूरं गमयन्तं तं दृष्ट्वा हलिनि विहितगरिमभरे दैत्यः स्वरूपम् आगात् दैत्यः स्वरूपम् आगात् दैत्यस्वरूपमागात् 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 यत् रूपात् यत् रूपात् यत् रूपात् सहि बलः अपि सहि बलः अपि सहि बलोऽपि सहि बलोऽपि सहि बलोऽपि यत् रूपात् सहि बलोऽपि यत् रूपात् सहि बलोऽपि यत् रूपात् सहि बलोऽपि चकितः अभूत् चकितः अभूत् चकितोऽभूत् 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 यत् रूपात् सहि बलोऽपि चकितोऽभूत् यद् रूपात् सहि बलोऽपि चकितोऽभूत् यद् रूपात् सहि बलोऽपि चकितोऽभूत् दैत्यस्वरूपमागात् यत् रूपात् सहि बलोऽपि चकितोऽभूत् दैत्यस्वरूपमागात् यत् रूपात् सहि बलोऽपि चकितोऽभूत् दैत्यस्वरूपमागात् यत् रूपात् सहि बलोऽपि चकितोऽभूत् त्वद्दूरं गमयन्तं तं दृष्ट्वा हलिनि विहितगरिमभरे दैत्यः स्वरूपमागात् यत् रूपात् सहि बलोऽपि चकितोऽभूत् त्वद्दूरं गमयन्तं तं दृष्ट्वा हलिनि विहितगरिमभरे दैत्यः स्वरूपमागात् यत् रूपात् सहि बलोऽपि चकितोऽभूत् त्वद्दूरं गमयन्तं तं दृष्ट्वा हलिनि विहितगरिमभरे दैत्यः स्वरूपमागात् यद् रूपात् सहि बलोऽपि चकितोऽभूत् त्वद्दूरं गमयन्तं तं दृष्ट्वा हलिनि विहितगरिमभरे दैत्यः स्वरूपमागात् यत् रूपात् सहि बलोऽपि चकितोऽभूत् त्वद्दूरं गमयन्तं तं दृष्ट्वा हलिनि विहितगरिमभरे
दैत्यः स्वरूपमागात् यद्रूपात् स हि बलोऽपि चकितोऽभूत् त्वद्दूरं गमयन्तं तं दृष्ट्वा हलिनिविहितगरिमभरे दैत्यस्वरूपमागात् यत् रूपात् स हि बलोऽपि चकितोऽभूत्।